आबाल्यात् आसीत् नाम चैल्ड्हुड इति वदामः। बाल्यतः तयोः महती प्रीतिः महान् स्नेहः। ते एको अहम् अत्र यद् वदामि तत् किञ्चित् अवधानपूर्वकं शृण्वन्तु। महान् स्नेहः अथवा महती प्रीतिः। किमर्थं महती स्नेहः न भवति? प्रीतिः इति स्त्रीलिङ्गम्, अतः महती प्रीतिः इति वक्तव्यम्। स्नेहः इति पुल्लिङ्गम्, अतः महान् स्नेहः इति वक्तव्यम्। तद् विशेषण विशेष्यभावस्य समानविभक्तिकत्वं प्रायः भवन्तः जानन्ति। आबाल्यात् आसीत् ते एकोदरे इव प्रवर्तेते स्म। एकदा सखी समेता शर्मिष्ठा जलक्रीडार्थं सरोवरं गतवती। तत्र ताः सर्वाः अपि बहुकालं जलक्रीडा विनोदम् अन्वभवन्। अमितोत्साहा देवयानी प्रथममेव तीरमासाद्य शर्मिष्ठायाः वस्त्रादिकम् अधरत्। यद्यपि तयोः महान् स्नेहः, अत्यन्तं प्रीतिः, महती मैत्री, मैत्री इत्युक्ते फ्रेंडशिप, तथापि किम् अभवत् एकस्मिन् दिने? ते इत्युक्ते ते द्वे, शर्मिष्ठा देवयानी च एकोदरे इव, एकोदरे नाम एकस्मिन् उदरे जाता इव, तन्नाम एकमातुः पुत्र्याः इव तथा प्रीत्या आस्ताम् इत्यर्थः। एकोदरे इव प्रवर्तेते स्म, व्यवहरन्ति स्म, व्यवहरतः स्म द्वे। एकदा एकस्मिन् दिने सखी समेता सख्या सह शर्मिष्ठा जलक्रीडार्थं सरोवरं गतवती। ते द्वे अपि गतवत्यौ जलक्रीडार्थं। तत्र ताः सर्वाः अपि, ताः इत्युक्ते अन्याः अपि सख्याः आसन् इत्यर्थः। ते द्वे एव न, अन्याः अपि आसन्, यतः बहुवचनमस्ति तत्र। बहुकालं जलक्रीडा विनोदम् अन्वभवन्। विनोदः एतदेकम् एंटरटेनमेंट। जलक्रीडा, जले स्विमिंग, तरणम् इति वदामः, तदपि एक विनोदः ते अनुभूतवन्तः। अमितोत्साह, अमित इत्युक्ते लिमिट् एव नास्ति, तथा न मितम् अमितम्, अत्यन्त उत्साह। देवयानी प्रथममेव तीरमासाद्य, सा जलक्रीडां समाप्य सरोवरस्य तीरम्, अयं बैंक ऑफ द रिवर इति वदामः, तीरम् आगत्य, आसाद्य इत्युक्ते प्राप्य, आगत्य किं कृतवती सा देवयानी? शर्मिष्ठाया वस्त्रादिकम् अधरत्। वस्तुतः देवयानी स्ववस्त्रं धरणीयमासीत्, किन्तु सा किं कृतवती? अत्यन्तम् उत्साहेन शीघ्रं तीरम् आगत्य शर्मिष्ठायाः वस्त्रादिकम् अधरत् इत्युक्ते धृतवती। लङ्लकारः। अग्रिम पेज गच्छामः। तदनन्तरम् आगता, पूर्वं सा आगतवती, अनन्तरं शर्मिष्ठा तीरम् आगच्छति। तदनन्तरम् आगता शर्मिष्ठा स्व आभरणानि धृतवती। आभरणं वस्त्रं सर्वम् इत्यर्थः। पूर्वतनवाक्ये वस्त्रम् इति अस्ति, किन्तु अग्रिमवाक्ये स्व आभरणानि इत्यपि अस्ति। आभरणानि धृतवतीं देवयानीं क्रोधेन एवं निनिन्द। यद्यपि ते द्वे अत्यन्तं सख्यौ, किन्तु स्वस्य वस्त्रम् आभरणं धृतवती सा इति कारणतः शर्मिष्ठा कुपिता अभवत्, क्रोधग्रस्ता। धृतवतीं देवयानीं क्रोधेन एवं निनिन्द, निनिन्द इत्युक्ते निन्दां कृतवती, तर्जनं कृतवती, भर्त्सनं कृतवती। हले भिक्षुकी, मम आभरणादि किमर्थं धृतवती? किं त्वाम् आत्मानं राजपुत्रीं मन्यसे? किं तव धैर्यं? देवयानी प्रत्युत्तरम् अदात्। मत्पिता तव राक्षस समूहस्य ज्ञानदाता, मत्पितरं विना राक्षस राज्यमेव नास्ति। एतदविचिन्त्य कस्तव प्रलापः इति उत्तरं दत्तम्। प्रथमं देवयानी आगतवती, अनन्तरं शर्मिष्ठा आगतवती। शर्मिष्ठा आभरणानि धृतवतीं देवयानीं दृष्ट्वा सा एवं निन्दावचनानि वदति, क्रोधेन, कोपेन। हले, हले इत्युक्ते, हला इत्युक्ते सखी इत्यर्थः। हे भिक्षुकी, किमर्थम् एषा भिक्षुकी इति सम्बोधनं करोति?
वृषपर्व राजा एषः किञ्चित् निम्नस्तरीयः शुक्राचार्यः। अतः स वदति भिक्षुकी मम आभरणादि किमर्थं धृतवती भवती? मम आभरणं तद् भवत्या न धरणीयं। किमर्थं भवती धृतवती? किं त्वाम् आत्मानं राजपुत्रीं मन्यसे? भवती किं महाराजस्य पुत्री अस्ति वा? अहं तु महाराजस्य पुत्री अस्मि। मम धर्तुं मम योग्यता अस्ति, मम अधिकारः अस्ति। भवती किमर्थं धृतवती? मन्यसे मन्यसे इत्युक्ते चिन्तयसि? किं तव धैर्यं? यद् धैर्यं तवतः मम आभरणं धर्तुं तावत् धैर्यमस्ति वा इति पृष्टवती। तदा देवयानी प्रत्युत्तरम् अदात्। अदात् इत्युक्ते दत्तवती। प्रत्युत्तरं वदति। किं वदति? मत्पिता, मत्पिता इत्युक्ते मम पिता तव राक्षससमूहस्य ज्ञानदाता। कः सः? शुक्राचार्यः। स एव गुरुः, राक्षसानां गुरुः सः। सः किं करोति? राक्षसानां ज्ञानं ददाति। तेषाम् अज्ञानमस्ति, अतः ज्ञानं ददाति मम पिता। मत्पितरं विना, मम पिता नास्ति चेत् राक्षसराज्यमेव न भवति। सः एव ज्ञानं ददाति। एतद् अविचिन्त्य कः तव प्रलापः? एतद् किं न जानाति भवती? मम पिता एतावन् श्रेष्ठः अस्ति, भवतां कृते सः ज्ञानं ददाति। एतद् अविचिन्त्य, एतत् चिन्तनं विना किमर्थम् एवं प्रलपति, असम्बद्धं प्रलपति इति का वदति? देवयानी प्रत्युत्तरं वदति। निनिन्द इत्युक्ते लिट् लकारः, एषः भूतकालः। निनिन्द इत्युक्ते अत्र अस्ति निन्दितवती, अनिन्दत् इत्यर्थः। निनिन्द, निन्दति इति लट् लकारे भवति। निन्दति, निन्दतः, निन्दन्ति इति। एतद् निनिन्द इति। अग्रिमं पृष्ठं गच्छामः। तदा शर्मिष्ठा क्रुद्धा, पुनः सा वदति, हे अलङ्कार मदोन्मत्ते, शृणु, मत्पितुः दयया तव पिता त्वं च जीवतः। युवाभ्यां मज्जनकः भिक्षां ददाति, नो चेत् युवयोः जीवनमेव नास्ति। एतदविज्ञाय कथं प्रलपसे इति देवयानी अभर्त्सयत्। भर्त्सयति इत्युक्ते तर्जयति इत्यर्थः। अनेन भर्त्सनेन क्रुद्धा देवयानी अहं राज्ये पादं न न्यसेयम् इति अरण्यं जगाम। एवं शर्मिष्ठा देवयान्योः इदानीं कलहः। मम आभरणं वस्त्रं भवती किमर्थं धृतवती इति। तदा शर्मिष्ठा वदति पुनः, क्रुद्धा क्रोपेन वदति, हे अलङ्कार मदोन्मत्ते, अलङ्कारं कर्तुं भवती इच्छति, मदः अस्ति भवत्याः, मदेन उन्मत्ता। उन्मत्ता इत्युक्ते किं म्याड्, पागल् इति वदामः खलु, तथा उन्मत्ता अस्ति भवती। शृणु, अहं वदामि, शृणोतु। मत्पितुः दयया, मम पितुः दयया, दया इत्युक्ते करुणा, अनुकम्पः, सिम्पति, दयया तव पिता त्वं च, भवती भवत्याः पिता च जीवतः। मम पितुः करुणया एव भवतोः जीवनं। युवाभ्यां मज्जनकः भिक्षां ददाति, भिक्षान्नेन भवन्तौ जीवन्तौ स्तः, नो चेत् युवयोः जीवनमेव नास्ति। युवयोः इत्युक्ते द्विवचनं, त्वं युवां यूयम् इत्यस्य युवयोः इति षष्ठी द्विवचनं। युवयोः जीवनमेव नास्ति। कृपया ये हस्तम् उत्तोलयन्ति, अन्ते वयं तस्य सम्भाषणं करिष्यामः। जीवनमेव नास्ति, एतद् अविज्ञाय कथं प्रलपसे? एतद् किं न जानाति भवती? एवम् असम्बद्धं प्रलपति। मम पिता भवतां कृते भिक्षां ददाति, नो चेत् भवतां कुत्र जीवनम् इति देवयानी अभर्त्सयत्। तस्याः महान् गर्वः, अहं राजपुत्री अस्मि इति अभर्त्सयत्। स्कोल्डिङ्ग् इति वदामः किल, तर्जितवती सा। अनेन भर्त्सनेन क्रुद्धा देवयानी, सापि कुपिता पुनः। सा किं कृतवती? अहं राज्ये पादं न नेसेयम्, अहम् अत्रैव तिष्ठामि, राज्यं वापस् न आगच्छामि एव, पादं न न्यसेयम्,
पदं न न्यसेयम् इत्युक्ते न अत्र अस्ति, न्यसेयम् इत्युक्ते स्थापयेयम्। अहं वापस् न आगच्छामि एव, अहम् अरण्ये एव तिष्ठामि। अत्र किं जलक्रीडार्थम् आगताः खलु, पुनः न आगच्छामि, भवती एवं कुपिता अस्ति, भवत्याः अधीने किमर्थम् अहं तिष्ठामि, न आगच्छामि अहम्। अहं राज्ये पादं न न्यसेयम्। न्यासः इत्युक्ते स्थापनम् इत्यर्थः। न्यासः न न्यसेयम् इति अरण्यं जगाम। कारण्यं जगाम? देवयानी अरण्यं जगाम इत्युक्ते गतवती इत्यर्थः। गच्छति, गच्छति क्रियापदस्य तन्नाम गमलृ, गतौ, तत् क्रियापदस्य लिट् लकारः जगाम इति। सामान्यतः लिट् लकारः परोक्षे एव उपयुज्यते। पूर्वकाले पुराणकाले यज्जातं तस्यैव लिट् लकारः उपयुज्यते। इदानीं यत् प्रवर्तते तत्र लङ् लकारः उपयुज्यते। लङ् अथवा लुङ् उभयतापि उपयुज्यते। अत एव तस्य सूत्रमेव परोक्षे लिट् इत्येव सूत्रं भवति। परोक्षं नाम न प्रत्यक्षम्। अतः अत्र जगाम, पूर्वतन स्लैड् मध्ये निनिन्द इत्यादिकम् आगतं। जगाम, गतवती। का गतवती? देवयानी कुपिता गतवती। भवती एवं सर्वं मां तर्जयति, भवतां भिक्षा नावश्यकी मम, अहम् अरण्यं गच्छामि, राज्यं न आगमिष्यामि इत्युक्त्वा देवयानी गता। अग्रे एतत् सर्वं श्रुत्वा शुक्राचार्योऽपि भृशं खिन्नः वनं गत्वा पुत्रीं बहुधा सान्त्वयितुं प्रायतत। शुक्राचार्यस्य पुत्री अस्ति, सहजं पुत्री राज्यं न आगच्छामि, अहम् अरण्यं गच्छामि इति वदति चेत् कस्य पितुः दुःखं न भवति। सः गच्छति, परन्तु सा नगरम् आगन्तुं न अङ्गीचकार। त्वां विना अहं नगरे कथं स्थास्यामि, त्वमेव हि मम प्राणः इत्युक्त्वा शुक्राचार्योऽपि वने एव तस्थौ। एतत् सर्वं श्रुत्वा राजा वृषपर्वः खिन्नः शुक्राचार्यम् उपेत्य यथा पूर्वं नगरे स्थातुं प्रार्थितवान्। किम् अभवत्? देवयानी सा अरण्यं गतवती, अहं राज्यं न आगमिष्यामि। एतत् सा अपमानिता, सा बहु तर्जितवती, तस्याः अपमाननम् अभवत्, न आगमिष्यामि। एतत् सर्वं श्रुत्वा शुक्राचार्यः नाम पितापि भृशं, भृशम् इत्युक्ते अधिकं, नितरां खिन्नः, खिन्नः इत्युक्ते खेदः, अपसेट् अभवत्, सः दुःखितः। वनं गत्वा पुत्रीं बहुधा सान्त्वयितुं, समाधानं कर्तुं प्रायतत। प्रायतत इत्युक्ते प्रयत्नं कृतवान्। यतते, यतते इति धातुः। यतते, यतेते, यतन्ते, यतसे, यतेते, यतद्वे, यते, यतावहे, यतामहे, आत्मनेपदी। यदि प्रयत्ने इति। अत्र प्र उपसर्गः, प्र अ द्वयं मिलित्वा प्रायतत इति लङ् लकारः। लङ् लकारः तन्नाम भूतकालः, प्रयत्नं कृतवान् इत्यर्थः। किं प्रयत्नं कृतवान्? पुत्र्याः समाधानार्थं, तथा न करोतु, भवती कृपया वापस् आगच्छतु इति सः प्रयत्नं कृतवान्। परन्तु किन्तु सा नगरम् आगन्तुं न अङ्गीचकार, न अङ्गीकृतवती, सा न अनुमतिं न कृतवती। एतदपि लिट्लकारः एव। त्वां विना अहं नगरे कथं स्थास्यामि इति एषः वदति, पिता वदति, भवतीं विना अहम् एकः कथं तिष्ठामि नगरे, कथं स्थास्यामि। एतद् भविष्यत्कालः। स्थास्यामि, तिष्ठति, तिष्ठामि इत्यस्य स्थास्यामि भविष्यत्कालः। त्वमेव हि मम प्राणः, भवती एव मम प्राणः, भवती नास्ति चेत् अहं कथं तत्र एकाकी नगरे सन्तोषेण कथं स्थातुं शक्नोमि इत्युक्त्वा शुक्राचार्यः अपि, शुक्राचार्योऽपि, अत्र पूर्वसन्धिः अस्ति, शुक्राचार्यो अपि वने एव तस्थौ। तर्हि अहमपि वने एव तिष्ठामि, त्वया सह, भवत्या सह, अहमपि नगरं न गच्छामि इति वने एव स्थितवान्। एतत् सर्वं श्रुत्वा राजा वृषपर्वः खिन्नः, तस्यापि दुःखम् अभवत्। शुक्राचार्यम् उपेत्य
उपेत्य इत्युक्ते तस्य समीपं गत्वा इत्यर्थः। उपेत्य शुक्राचार्यस्य समीपं गत्वा, पूर्वतनकथायामपि कदाचित् समेत्य इति आगतमासीत्, अत्र उपेत्य इति कश्चन पृष्टवान् आसीत्। उप इति उपसर्ग भवति, इण् गतम् इति धातुः भवति, इ अनन्तरं तत्र पुनः उपसर्गः भवति, अतः अत्र उपेत्य, उपेत्य नाम समीपं गत्वा इत्यर्थः। शुक्राचार्यम् उपेत्य उपसृत्य इत्यर्थः, समीपं गत्वा यथा पूर्वं नगरे स्थातुं प्रार्थितवान्। कृपया भवान् अरण्ये मा तिष्ठतु, आगच्छतु, नगरम् आगच्छतु इति सः प्रार्थितवान्। कः प्रार्थितवान्? वृषपर्व राजा। अग्रे शुक्रस्तु, शुक्रः इत्युक्ते शुक्राचार्यः, शुक्रस्तु देवयानीं विना आगन्तुं न इच्छत्। देवयानी पुत्री न आगच्छामि इति वदति, पुत्रीं विना पिता न आगच्छति, उभौ अपि न आगच्छतः एषः वृषपर्व प्रार्थयति, कृपया आगच्छन्तु, एवं न कुर्वन्तु इति सः प्रार्थयति। शुक्रस्तु देवयानीं विना आगन्तुं न इच्छत्, न ऐच्छत् इति, इच्छति, इच्छति इति क्रियापदस्य ऐच्छत् इति तद् किं तद् भूतकालः लङ्लकारः। न ऐच्छत् न इच्छत् इति वृद्धिसन्धिः। न इष्टवान् इत्यर्थः अत्र अस्ति। न इष्टवान्, कः न इष्टवान्? शुक्राचार्यः। पुत्रीं विना सोऽपि नगरम् आगन्तुं न इष्टवान्। यद्यपि वृषपर्वराजा बहुधा प्रार्थयति, कृपया आगच्छतु, एवं न करोतु, आगच्छतु इति प्रार्थयति, किन्तु सः न इष्टवान्। तदा स राजा इत्युक्ते वृषपर्व देवयानीं नगरम् आगन्तुम् अनेकदा सान्त्वयामास। सान्त्वनं नाम समाधानं। बहु प्रकारेण, विविध प्रकारेण नगरम् आगच्छतु इति सः प्रार्थितवान्। सान्त्वयामास इत्यपि लिट्लकारः। किमिति वदति? हे गुरुपुत्री, मम पुत्रिकायाः अपराधं क्षमस्व। स किं वदति इति अत्र अस्ति। हे गुरुपुत्री, मम पुत्रिकायाः, मम पुत्री किमपि किमपि उक्तवती भवतीं, मम आभरणं धृतवती, मम वस्त्रं धृतवती, कियत् धैर्यं भवत्याः, भवती भिक्षुकाः इति बहु तर्जितवती, सा निन्दितवती। तस्याः वचनानि कृपया क्षमां करोतु, तस्याः अपराधं क्षमस्व, क्षमां करोतु। शुक्राचार्येण विना राक्षसलोकः सुखं न जीवति। शुक्राचार्यः अत्यावश्यकः, अस्माकं गुरुः सः, नो चेत् राक्षसलोकस्य सुखमेव न भवति। अस्माकं ज्ञानदाता अस्ति सः, ज्ञानदाता स एव खलु। भवतीं विना आचार्यः नगरसीमामपि स्प्रष्टुं न इच्छति। स्प्रष्टुम् इत्युक्ते टच्, नगरसीमा, सीमा इत्युक्ते नगरस्य बार्डर्, नगर समीपमपि आगन्तुं न इच्छति भवतीं विना। भवती आगच्छति चेत् सोऽपि आगच्छति, अतः स स्प्रष्टुमपि न इच्छति, न इच्छति, नेच्छति गुणसन्धिः। अतः राक्षसप्रजासु कृपां कृत्वा, कृपा करुणा, दयां, कृपया अस्माकम् उपरि दयां करोतु। राक्षसप्रजासु पित्रा सह पुरं प्रविश, पित्रा सह, भवत्याः जनकेन सह पुरं, पुरम् इत्युक्ते नगरम्, अस्माकं नगरं प्रविश, आगच्छतु इति सः बहुधा तां प्रार्थितवान्। अग्रे इति सम्प्रार्थयत्, पूर्वम् इति अस्ति, प्रार्थितवान्, समिति उपसर्गः। तदा देवयानी तदा देवयानी उत्तरं वदति। किं वदति सा? तव पुत्री, सा वृषपर्व राजानं वदति, तव पुत्री सखी समक्षं मां पराभूतवती, सर्वासां सखीनां पुरतः मम किम् अपमाननं कृतवती, सा पराभूतवती। अतः सा सखी शतपरिवृता अत्र आगत्य कञ्चित् कालं मां सेवेत चेत् अहं पुनः नगरम् आयास्यामि, नो चेत् अत्रैव स्थास्यामि इति अवोचत्। राजा सद्य एव पुरं गत्वा अन्तःपुरं प्रविश्य स्वदुहितरं देवयानीं
सेवितुं लालनया उक्तवान्। यदा एषः बहुधा प्रार्थितवान् कृपया नगरम् आगच्छन्तु इति, तदा देवयानी किञ्चित् निर्बन्धं करोति। वयं कण्डीशन् इति वदामः खलु, एवं सा करोति चेत् अहम् आगच्छामि। देवयानी किं वदति? तव पुत्री सखी समक्षं मां पराभूतवती। सर्वेषां पुरतः एवं सा उक्तवती। पराभवः इत्युक्ते पराजय, माम् अपमाननम्। अतः तया इदानीं किं करणीयं? वयं पनिश्मेण्ट् इति वदामः खलु, दण्डनं। तया किं करणीयं? सा सखी शतपरिवृता। सखी शतम् इत्युक्ते 100, शतम् इत्युक्ते जानन्ति। सखी शतपरिवृता, शतसखीभिः सह तया अत्र आगन्तव्यं। परिवृता इत्युक्ते ताभिः सह अत्र आगत्य कञ्चित् कालं, नाम स्वल्पकालं मां सेवेत चेत्, मम सेवां करोति चेत्, कण्डीशन् तस्याः, अहं पुनः नगरम् आयास्यामि। आयास्यामि इत्युक्ते आगमिष्यामि, याति इति क्रियापदस्य नगरं पुनः आयास्यामि, नो चेत् अत्रैव स्थास्यामि। यदि सा एतद् न करोति तर्हि अहं न आगमिष्यामि, अहम् अरण्ये एव स्थास्यामि, अत्र एव, अत्रैव वृद्धिसन्धिः स्थास्यामि इति अवोचत्। इति अवोचत्, इत्यवोचत् इति यण् सन्धिः। अवोचत् इत्युक्ते अवदत् इत्यर्थः। अत्र अवदत् इत्यत्र वद इति धातुः, अवोचत् इत्यत्र वच इति धातुः। धातु भिन्नः किन्तु अर्थः समानः। अत्र वच परिभाषणे इति धातुः, तत्र वदव्यक्तायाम् इति धातुः, अर्थः समानः। अवोचत्, का अवोचत्? देवयानी अवोचत्, भवतः पुत्री शतसखीभिः सह आगत्य किञ्चित् कालं मम सेवां करोति चेत् अहं पुनः नगरम् आगमिष्यामि, नो चेत् न। राजा एतत् श्रुत्वा राजा वृषपर्वा किं करोति? सद्य एव तत्क्षणमेव पुरं गत्वा, एतत् तु सर्वं प्रचलति अरण्ये, नगरं गत्वा अन्तःपुरं प्रविश्य स्वदुहितरं, स्वपुत्रीं, दुहितरम् इत्युक्ते द्वितीया विभक्ति एकवचनं, दुहिता इत्यस्य। यथा मातरम् इति भवति, माता मातरौ मातरः, मातरम् इति द्वितीया एकवचनं, तथैव दुहितरम् इति। स्वपुत्रीं देवयानीं सेवितुं लालनया उक्तवान्। अत्यन्तं प्रीत्या सः पुत्रीं बोधितवान्, भवती आगच्छतु, शर्मिष्ठायाः सेवां करोतु इति पिता पुत्रीम् उक्तवान्। अग्रे, परं सा न अङ्गीकृतवती। यद्यपि पिता उक्तवान् भवती आगच्छतु, तस्याः सेवां करोतु इति, किञ्चित् वदामः खलु आङ्ग्लभाषायां प्रेस्टीज् प्रश्नः, अस्माकं बहु गौरवस्य प्रश्नः, परं सा न अङ्गीकृतवती। तदा सः, हे पुत्री, यद्येतत् कर्म तव गौरवभङ्गाय इति चिन्तयसि, तर्हि राक्षसलोकः सर्वोऽपि अज्ञान अन्धकारेण अचिरादेव नश्येत्। शुक्राचार्यं विना अस्माकं जीवनमेव नास्ति। अतः राज्यक्षेमः प्रधानं वा तव गौरवं प्रधानं वा? अत्र प्रश्नद्वयं, राज्यक्षेमः प्रधानं वा तव गौरवं प्रधानं वा इति सम्यक् परिशीलय, सम्यक् आलोच्य यथा ते रोचते तथा कुरु इत्युक्त्वा विषादेन स्वभवनं जगाम। सोऽपि दुःखितः अस्ति वृषपर्वा। किं वदति सा? बहुधा उक्तवान् किन्तु सा न अङ्गीकृतवती, परं सा न अङ्गीकृतवती। तदा सः इत्युक्ते वृषपर्वा, हे पुत्री, यद्येतत् कर्म तव गौरवभङ्गाय इति चिन्तयति, तव प्रेस्टीज् प्रश्नः, गौरवस्य प्रश्नः, अहं किं मम सेविकायाः समीपं गत्वा तस्याः सेवाम् अहं किमर्थं करोमि इति यदि भवती आत्मनः गौरवभङ्गः भवति, मम अपमाननम् इति यदि भवती चिन्तयति, तर्हि अस्माकं राक्षसलोकः सर्वोऽपि अज्ञान अन्धकारेण अचिरादेव नश्येत्। कारणं शुक्राचार्यः एतेषां गुरुः, अज्ञानमेव अन्धकारः, अज्ञानान्धकारस्य निवारकः सः शुक्राचार्यः। यदि भवती एवं न करोति, ते न आगच्छन्ति, तदा अस्माकं
राक्षसलोकः एव अचिरात्, अचिरात् इत्युक्ते शीघ्रं, शीघ्रमित्यर्थः, शीघ्रं नश्यं भवति। अतः शुक्राचार्यं विना अस्माकं जीवनमेव नास्ति। सः अस्ति चेदेव अस्माकं जीवनं, नो चेत् मरणमेव। अतः राज्यक्षेमः, अस्माकं राज्यस्य क्षेमः, गौरवं तद् प्रधानं वा, तद् मुख्यं वा, अथवा तव गौरवं प्रधानं वा इति सम्यक् परिशीलय, सम्यक् चिन्तयतु भवती। सम्यक् आलोच्य सम्यक् चिन्तनं कृत्वा यथा ते रोचते तथा कुरु, यथा ते रोचते, यथा भवती रोचते, भवती यति इच्छति तथा कुरु। तस्याः कृते एव सः निर्णयं त्यक्तवान्। एतद् आप्शन् द्वयमस्ति अत्र। किमस्ति? भवत्याः गौरवं मुख्यं चेत् अस्माकं राज्यं नश्यति। यदि राज्यस्य क्षेमं चिन्तयति, गत्वा तस्याः सेवां करोतु। सम्यक् आलोच्य भवती यथा रोचते तथा करोतु। अत्र आगच्छति यथा योग्यं तथा कुरु इति शङ्कराचार्यस्य स्तोत्रेपि एकम् आगच्छति। भवत्या यथा रोचते तथा करोतु इत्युक्त्वा सः विषादेन तत्र न स्थितवान्। विषादः इत्युक्ते खेदः इति। विषादः इत्युक्ते शिवः इत्यपि अर्थः अस्ति। विषम् अत्ति सर्वे जानन्ति इति चिन्तयामि। विषम् अत्ति नाम तन्नाम शिवः इत्यर्थः। अत्ति इत्युक्ते खादति, अधभक्षणे। विषादः इति शिवः इत्यपि अर्थः अस्ति, किन्तु अस्मिन् सन्दर्भे विषादः इत्युक्ते खेदः इत्यर्थः। यतः बहवः अर्थाः भवन्ति। विषादेन स्वभवनं जगाम। स तत्र न स्थितवान् एव, पुनः पुनः वक्तुं न स्थितवान्, स तत्र गतवान्। जगाम इत्युक्ते गतवान्, अगच्छत्, लिट्लकारः। अग्रे गते पितरि, यदा पिता स्वभवनं जगाम, गतवान्, शर्मिष्ठा एवम् अचिन्तयत्, अहो कीदृशी परिस्थितिः, कथं राजपुत्री अहं तां सेवेयम्, एवं सति गौरवहानिरेव खलु। परन्तु देवयानीं त्यक्त्वा शुक्राचार्यः नगरं न आयास्यति, नायास्यति, सवर्णदीर्घसन्धिः, न आयास्यति, नायास्यति। आचार्येण विना राक्षसानाम् अस्माकम् अज्ञानतमः न नश्यति। मम हेतोः राज्यं नश्येत्। गते पितरि, यदा पिता एवम् उक्त्वा गतवान्, भवती यथा इच्छति तथा करोतु इति उक्त्वा गतवान् सः वृषपर्व स्वभवनं गतवान्। तदा शर्मिष्ठा एवम् अचिन्तयत्, एवं चिन्तितवती। लङ्लकारः अचिन्तयत्। किमिति? अहो कीदृशी परिस्थितिः, कीदृशी परिस्थितिः आगता मम, कथं राजपुत्री, अहं तु राजपुत्री अस्मि, महाराजस्य पुत्री अस्मि, सुता अस्मि, कथम् अहं तां सेवेयम्। सा तु सेविका अस्ति, तस्याः सेवा किं मया करणीया? अहं तां सेवेयम्, किमर्थं मया करणीयम्? एवं सति गौरवहानिरेव खलु। यदि अहं राजपुत्री सेविकायाः सेवां करोमि चेत् मम गौरवहानिः। किन्तु परन्तु देवयानीं त्यक्त्वा शुक्राचार्यः नगरं न आयास्यति। देवयानी यदि न आगच्छति, तस्याः पिता शुक्राचार्यः अपि नगरं न आगच्छति। न आयास्यति इत्युक्ते न आगमिष्यति अत्र अस्ति। एतद् भविष्यत्कालः, न आगमिष्यति। आचार्येण विना राक्षसानाम् अस्माकम् अज्ञानतमः न नश्यति। यदि शुक्राचार्यः न आगच्छति, राक्षसानां, वयं सर्वे राक्षस वंशजाः, अस्माकम् अज्ञानं बहु अस्ति। अज्ञानतमः, तमः इत्युक्ते अन्धकारः। सामान्यतः तमः नाम अज्ञानं, प्रकाशः नाम ज्ञानम् इति वयं चिन्तयामः। न नश्यति। मम हेतोः राज्यं नश्यति। हेतुः इत्युक्ते कारणं, हेतोः कारणात्, मत्कारणतः राक्षसराज्यमेव नश्येत् इति सा चिन्तयति। अग्रिम स्लैड् गच्छामः। व्यक्तिगौरवापेक्षया समाजश्रेयः मुख्यं भवति। समाजक्षेमेणैव व्यक्तिक्षेमः नान्यथा। अतः मया देवयानी सेवनीया एव इति विचिन्त्य सखीशतपरिवृता
वनं गत्वा देवयानीं क्षमां याचयित्वा कञ्चित् कालं देवयानीं संसेव्य तां शुक्राचार्येण सह नगरम् आनयत्। व्यक्तिगौरव अपेक्षया समाजश्रेयः मुख्यं भवति। सर्वदा समाज इत्युक्ते यद् वयम् इदानीं सोसैटी इति यद् वदामः, समाजः, जनानां समूहः एव समाजः इत्युच्यते। समाजस्य श्रेयः इत्युक्ते उत्तमं, तस्य उन्नतिः इत्यर्थः। केवलं मम निमित्तम् अहं चिन्तयामि चेत् समाजः एव गच्छति, जनसमूहः नष्टः भवति, तद् मुख्यं भवति। अतः समाजक्षेमेण एव व्यक्तिक्षेमः न अन्यथा न। अतः अहम् इदानीं किं करोमि, मया देवयानी सेवनीया एव, एषः कर्मणि प्रयोगः, मया देवयानी सेवनीया एव, सेवनीयैव वृद्धिसन्धिः, तन्नाम अहं देवयानीं सेवेयम् इति कर्तरि चेत् इदानीं मया किं करणीयं, मम गौरवहानिः भवति चेदपि चिन्ता नास्ति, समाजस्य श्रेयः, समाजस्य लक्ष्यं मनसि निधाय मया किं करणीयं, देवयानी सेवाम् अहं करिष्यामि इति विचिन्त्य सखी शतपरिवृता, तस्याः कंडीशन् आसीत् खलु, तस्याः निर्बन्धः, शतसखीभिः सह आगत्य मम सेवा करणीया इति शर्मिष्ठा उक्तवती। अतः वनं गत्वा देवयानीं क्षमां याचयित्वा कञ्चित् कालं देवयानीं संसेव्य किं करोमि, अहं स्वल्पकालं तस्याः संसेव्य इत्युक्ते सेवां कृत्वा तां शुक्राचार्येण सह नगरम् आनयत्। तस्याः निर्बन्धः समाप्तः, स्वल्पकालं तस्याः सेवां कृतवती सा, अनन्तरं तस्याः पित्रा शुक्राचार्येण सह सा नगरम् आगतवती। अस्ति वा अग्रिम स्लैड् अस्ति वा, समाप्तं वा अग्रे? हाँ, राजा वृषपर्वः आचार्यः शुक्रश्च नितराम् अतुष्यताम्। एतौ देवयानी पिता शुक्राचार्यः प्रत्यागतौ इत्यतः इदानीं वृषपर्वराजा आचार्यः शुक्रः च शुक्रश्च इति श्चुत्वसन्धिः, भवन्तः जानीयुः, श्चुत्वसन्धिः शुक्रः च शुक्रश्च, नितराम् इत्युक्ते अत्यन्तं, अतुष्यताम् असन्तोषम् अनुभूतवन्तौ, अतुष्यताम् द्विवचनम् उभौ इत्यर्थः। पश्यत व्यक्तेरपि समाज एव मुख्यः इति निरूपितवती शर्मिष्ठा। शर्मिष्ठा किं निरूपितवती इदानीं, व्यक्ति अपेक्षयापि समाजः एव मुख्यः, प्रधानः, उत्कृष्टः इति सा प्रदर्शितवती स्वस्य व्यवहारद्वारा। एषा भावना सर्वदा सर्वेषां हृदयेषु भवेत्, तदैव सर्वेषां सुखं शान्तिश्च स्याताम्। स्याताम् इति अत्र द्विवचनं, किमर्थं, सर्वेषाम् इत्युक्ते सर्वजनानां सुखं शान्तिः इति द्वयम् अस्ति खलु, एतद्द्वयं स्याताम् इत्युक्ते भविष्यतः। अतः व्यक्ति क्षेमापेक्षया अपि समाजस्य क्षेमः चिन्तनीयः अस्माभिः इति तात्पर्यं शर्मिष्ठा कथाद्वारा अत्र निरूपितम् इति अस्या तनाम नीतिः। व्यक्ति गौरव अपेक्षया अपि समाजस्य गौरवं द्रष्टव्यम् इत्येव तात्पर्यम् इति इयं कथा समाप्ता। नमस्ते भगिनि। नमस्ते। अत्र क्षमां करोमि, किञ्चित् विलम्बः अभवत्, अपि च मया आरम्भे एव वक्तव्यम् आसीत्। प्रायः सर्वे गतसप्ताहे निरीक्षां कुर्वन्तः आसन्, अहं नितराम् अस्वस्था आसम्, अतः क्षम्यताम्। चिन्ता मास्तु, अग्रिमकक्षायां प्रश्नः पृच्छामि। ममापि आनन्दः अस्ति, भवन्तः सर्वे पृच्छन्ति, ममापि वक्तुम् इच्छा अस्ति, किन्तु श्वः पृच्छन्तु। वयम् अद्य किञ्चित् समस्या अभवत्, श्वः किञ्चित् पृच्छन्तु कृपया इति अहं चिन्तयामि।
अस्तु वा? हा हा, जयराम महोदयः वा? कः वदति? न नमो नमः। सत्य महोदय वदामि। तत्र नमस्कारः। समासः अस्ति हा, सखी परिवृता इति। तत्र शतसखी अपि वक्तुं शक्यते वा? तद् किञ्चित् द्रष्टव्यं महोदय, हा शुद्धिकौमुदी मध्ये अस्ति वा इति हा दृष्ट्वा वदामि। हा शतसखी, सखी शत इति किल तद्। हा हा हा। हा, द्वितीयप्रश्नः अस्ति प्रलपसे इति आत्मनेपदधातुः वा परस्मैपदे? हा, तत्र कदाचित् उभयपदी अस्ति वा इति चिन्तनीयं। प्रलपति इति अस्ति, हा हा अथवा तत्र कदाचित् किं भवति, अहं दृष्ट्वा वदामि महोदय, किमर्थम् इत्युक्ते कदाचित् आर्षप्रयोगः भवति वस्तुतः। सिद्धान्तकौमुद्यां परस्मैपदी भवति, प्रलपति इति अस्ति, हा किन्तु हा प्र उपसर्गवशात् प्रलपते इति अस्ति वा विकल्पेन अथवा उभयपदी अस्ति वा इति किञ्चित् मम बुद्धौ नास्ति इदानीं। कदाचित् यदि उभयपदी स्यात् तर्हि भवितुमर्हति। अथवा कदाचित् एकम् इदानीं तद् न स्मरामि, आर्षप्रयोगे कदाचित् अत्र सिद्धान्तकौमुद्याम् अविद्यमानमपि आत्मनेपदित्वेन भवति। उदाहरणार्थं लभति, लभति इति किञ्चन अस्ति। हा हा, लभते लभते इति, परन्तु एतदहं चिन्तयामि। एकं तु सखी शत परिवृता इति प्रश्नः आसीत्, प्रलपसे इति द्वयम् आसीत्, तद्वयम्। अन्यत् किमपि अस्ति वा अन्य एतादृश? यतः जिज्ञासा वतां, ममापि महती जिज्ञासा भवति। तदेव मम प्रश्नः समाप्तः। आमप्ता, अस्तु। अन्यः कोऽपि? नमस्ते भगिनी, मम प्रश्नाः तु सन्ति, किन्तु अहं श्वः पृच्छामि वा? प्रश्नं वदतु यदि तद्। मम प्रथमः प्रश्नः अस्ति, अस्यां कथायां न, पूर्वतन एकं निमिष, कथायाः नाम अस्ति उत्तमः धर्मः। तस्यां कथायां, तस्याः कथायाः अन्ते एकं वाक्यम् अस्ति। अहं मन्ये तत् वाक्यं शुद्धं न इति। अहम् इदानीं पठामि, परोपकारात् परं देवपूजनं न अस्ति इति तस्मै आशीः दत्त्वा तौ अन्तर्हितौ अभवताम्। आशीः तु प्रथमा एकवचनम् अस्ति वा? आशिषं दत्त्वा अथवा आशिषः दत्त्वा एव शुद्धम्। किन्तु तस्यां कथायां तु लिखितम् आशीः दत्त्वा, तत्तु शुद्धं न, अशुद्धं। वस्तुतः महोदय, वस्तुतः एतद् यद् चित्तूरु, अहं तद् पश्यामि, परन्तु अत्र यद् पुस्तकम् अस्माभिः इदानीं स्लैड् मध्ये स्थापितं, यावत् शक्यम् अस्माभिः परिष्कृतम्, अत्र बहवः दोषाः सन्ति। अहमेव वस्तुतः परन्तु एतद् पण्डितैः कृतमस्ति, कथं वयं तु अवराः, तेभ्यः अवराः वयं। न इत्युक्ते ते तु ज्ञानिनः, परन्तु कथम् एवम् इति ममापि कुत्रचित् प्रश्नः अस्ति। किन्तु तद् अस्तु, अहम् एतद् मनसि निधाय एतद् श्वः चिन्तयामि। अस्तु, अस्यां कथायाम् अपि मम केचन प्रश्नाः सन्ति, किन्तु इदानीं तु समयः नास्ति। एवं कर्तुं शक्यते, अहं कदाचित् श्वेतां पृच्छामि, यदि मम पर्सनल ऐडी न, यदि व्योमा द्वारा, यतः अहं सर्वेषां डौट् करोमि चेत् मम 24 hours तदेव करणीयं स्यात् उत्तरम्। अतः अत्रैव प्रश्नः वरम् इति चिन्तयामि। यदि तथा
किञ्चित् स्टाण्डर्ड् सूत्रसहितं जिज्ञासा चेत् मयापि किञ्चित् सिद्धान्तकौमुदी द्रष्टव्या भवति। अतः किञ्चित् पूर्वमेव पृच्छन्ति चेत् अहम् अग्रिमकक्षायां वदिष्यामि। अस्यां कथायाम् एकः प्रश्नः अस्ति मम। अहं पठामि इदानीं। सखी शतपरिवृता वनं गत्वा देवयानीं क्षमा याचयित्वा, किन्तु अत्र तु देवयान्याः क्षमां याचयित्वा एव शुद्धम् अस्ति। न महोदय, तत्र द्विकर्मकं भवति खलु। इदानीं शिष्यः गुरुं क्षमां याचते, अस्तु, द्विकर्मके भवति तद्। यतः एषः पुरुषः गां पयः दोग्धि इति द्विकर्मक भवति खलु। तत् भवति, तद् द्विकर्मके भवति। अस्तु अस्तु भगिनि। अस्तु, तर्हि अहं श्वः पृच्छामि। भवतः नाम जयरामः वा? जयराम, नमो नमः। जयराम। अस्तु अस्तु महोदय, धन्यवादः। अहं वेङ्कटरामन्। That the third slide that I think that some spelling mistake is there. I think it going for instead of Sarmisha only Kobena Vadati. Instead of that Devayani Kobena Vadati is meaning is there. एवं वा? Third slide or fourth slide. अहम् इदानीं मम अत्र तद् स्टाप् कृतवन्तः स्लैड्स्। अहं पुनः पश्यामि, परन्तु उभेपि क्रुद्धे स्तः, तत्र परस्परं कलहः भवति। Sarmishta only Kobena Vadati to Devayani, no? तस्यापि कोपः अस्ति। Second time Sarmishta only Kobena Vadati Devayani. Adaga Devayani gone to Aranyam. Na? The wordings is coming there. Devayani is Kobena Vadati, meaning is coming. इति अस्ति वा तत्र? थर्ड स्लाइड वा? भवान् स्क्रीनशॉट स्वीकृतवान् वा? No, I am not having any book or screenshot. चिन्ता नास्ति, वयम् एतत् अपलोड करिष्यामः महोदय। एतत् स्लाइड्स् फुल् अपलोड करिष्यामः। भवन्तः स्वीकृतवन्तः। Kobena Bhakwadan there, no? And that some last word Devayani is Kobena Vadati is coming there. Sarmishta only Kobena Vadati to Devayani. No? देवयानी क्रोधेन एवं तत्र एवम् अस्ति, स्वाभरणानि धृतवतीं देवयानीं क्रोधेन एवं निनिन्द। किमर्थं मम आभरणानि किमर्थं धृतवती, किं त्वाम् आत्मानं राजपुत्रीं मन्यसे, किं तव धैर्यम् इति। देवयानी प्रत्युत्तरम् मत्पिता इति कस्तव प्रलापः। तदा शर्मिष्ठा क्रुद्धा। अस्तु महोदय, पश्यामः, एतत् किञ्चित् अहं दृष्ट्वा। धन्यवादः। श्वः मिलामः वयं पुनः। धन्यवादः, पुनर्मिलामः। धन्यवादः।